मूकपञ्चशती आर्याशतकम्। कारणपरचिद्रूपा काञ्चीपुरसीम्नि कामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीनिलयम् करधृतकोदण्डबाणसृनिपाशम् कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषणा चिन्तामणिरेव काञ्चीनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमश्चायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वम् पञ्चशरशास्त्रबोधना परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारम् परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौले ऐकात्म्यप्रकृति काञ्चीमध्यगतम् ऐन्दवकिशोरशेखरमैदं पर्यं चकास्ति निगमानाम् श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयाम् आद्यामारूढयौवनाटोपाम् आगमवसन्तकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभरा शृङ्गारितमाश्रयामि काञ्चीगतम् गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तम् काञ्चीरत्नविभूषां कामपि कन्दर्भसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनां कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम् आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवमाम्नायात् रहस्यमन्तरवलम्बे अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीम्नि दृश्येन अनुबद्धं मम मानसमरुणिम सर्वस्वसम्प्रदायेन अङ्कितशङ्करदेहाम् अङ्कुरितो रोजकङ्कणाश्लेषै अधिकाञ्चि नित्यतरुणीमद्राक्षं काञ्चिदद्भुतां बालाम् मधुरधनुषा महीधरजनुषा नन्दामि सुरभिभानजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्चीमनो मे मनसि च साम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीम् अम्बुमयीमिन्दुमयीम् अम्बामनुकम्पम् आदिं माम् ईक्षे लीनस्थितिमुनिहृदये ध्यानस्तिमितं तद तपस्यदुपकम्पम् पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यम् श्वेतामन्धरहसिते शाखा मध्ये च वाङ्मनोतीता शीतालोचनपाते स्मिता कुचसीम्नि शाश्वती माता पुरतः कदानुकरवै पुरवैरिविमर्दपुलकिताङ्गलताम् पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीं पुण्या कापि पुरन्ध्री
पुङ्कितकन्दर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमथनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीमनिकम्पायाः तरुणिम सर्वस्वमाद्यमद्राक्षं पौष्टिककर्मविपाकं पौष्पशरं सविदसीं निकम्पायाः अद्राक्षमात्तयौवनमभ्युदयं कञ्चिदत्त शशिमौलेः संश्रितकाञ्चीदेशे सरसिददौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविशिकं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीकेलनमादिममारुण्यभेदमाकलये उररीकृतकाञ्चीपुरीम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीम् उपास्महे शम्भोः येन शिशुदीर्घलोचनम् येन परिपन्ति सन्ततं भजताम् एकाम्रनादजीवितमेवं पददूरमेकमवलम्बे स्मयमानमुखं काञ्चीम् अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुर्वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषी काञ्चीदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारं कुलगिरिपरिबृढ कुलैकमणिदीपे वीक्षे महि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रम समवायसारसन्नाहं कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमिकम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुध वीर्यसारसंरम्भं कुड्मलितकुचकिशोरै कुर्वाणै काञ्चीदेशसौहार्दं कुङ्कुमशोणैर्निचितं कुशलपदं शम्भुसुकृतसम्भारै अङ्कितकचेन केनचेद् అందం కరణౌషధేన కమలానాం అంతఃపురేణ శంభో అలంక్రియా కాపి కల్ప్యతే కాంచ్యాం ఉరరీకరోమి సతతం ఊష్మలపాలేన లాలితం పుంసా ఉపకంపముచితఖేళనం ఉర్వీధరవంశ సంపదున్మేషం అంకురిత స్తనకోరకం अंकालङ्कारमेकचूतपतेः आलोके महि कोमलम् आगमसंलापसारयाथार्थ्यम् पुञ्जितकरुणमुदञ्चित शिञ्जितमणिकाञ्चि किमपि काञ्चीपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनम् लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरचिकुरै मदनागमसमयदीक्षितकटाक्षै मण्डितकम्पातीरै मङ्गलकन्दैर्ममास्तु सारूप्यं वदनारविन्दवक्षो वामाङ्कतटीव संवदीभूता पुरुपत्रितये त्रेधा पुरन्द्रीरूपा त्वमेव कामाक्षी भादाकरीं भवाब्धे आधाराद्याम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः कलयाम्यन्तः शशधरा कलयाङ्कितमौलिममल चिद्वलयाम्
अलयाम् आगमपीति निलयां वलयां कसुन्दरीमम्बां शर्वादिपरमसाधक गुर्वानीताय कामपीठजुषे सर्वाकृतये शोनिमगर्वायास्मै समर्प्यते हृदयम् समयासान्ध्यमयूखैः समया बुद्धया सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किं नु तादाद्यम् जन्तोस्तव पदपूजना सन्तोषतरङ्गितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्धोरम्बः शुभं ब्रह्मीति शिला कुण्डलिकुमारि कुटुले चण्डिचराचर सवित्रि चामुण्डे गुनिनि गुहारिनि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अविधाकृतिभिर्विधाकृति अचिधाकृतिरपि चिधाकृतिरात्मतः अनहन्ता तमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम् शिव शिव पश्यन्ति समं श्रीकामाक्षि कटाक्षिता पुरुषाः विपिनं भवनमं मित्रं मित्रं लोष्टं च युवतिबिम्बोष्टम् कामपरिपन्थि कामिनी कामेश्वरि कामपीठमध्यगते कामधुगा भवकमले कामकले कामकोटिकामाक्षी मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुकचन्द्रसमाभां नमामि कामाक्षी।